सत्यव्रतस्य द्रमिलाधिभर्तुर्नदी जले तर्पयतस्तदानीं कराञ्जलं सञ्ज्वलिदा कृतिस्त्वमदृश्यथा कश्चन बालमीनः क्षिप्तं जले त्वाम् चकिदं विलोक्य निन्येम्बुबत्रेण मुनि स्वगेगम् स्वल्पैरहोभि कलशीं च कूपं बावीं सरश्चानशिषे विभो त्वं योगप्रभावाद्भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्टो मुना कल्पदिदृक्षुमेन सप्ताहमास्वेदि वदन्न यासि प्राप्ते वारिधारा परिप्लुतेय भूमितले मुनीन्द्र सप्तर्षिभिः सार्धम् अपारवारिण्युद्घूर्णमान धरां त्वदादेशकरीमवाप्ताम् नौरूपिणीवारुरुहुस्तदा तत कम्ब ते तत्कम्बकम्ब्रेषु च तेषु भूयस्त्वमम्बुधेः आविरभूर्मघीयान् झषाकृतिं यो जनलक्ष दीर्घा दधानमुच्चैस्तर तेजसं मुनयस्त्वदुक्द्या निरीक्ष्यतुष्टा मुनयस्त्वदुग्न्या त्वत्तुङ्गशृङ्गे तरण्यबन्धु आकृष्टनौगो मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परं चोपदिशन्नचारीः कल्पावधौ सप्तमुनीं पुरोवत् सत्यव्रतभूमिपन्तं वैवस्वदाख्यं मनुमादधानः क्रोधाद्धयग्रीवमभिद्रुतो भूः निपात्य निपात्यदैत्यं निगमान् गृहीत्वा विनिजय प्रीतहृदय ददानः प्रभञ्जनागारपदाय प्रपायाः